प्रिय भक्तों, भगवान शिव को सबसे अधिक परोपकारी देवता के रूप में जाना जाता है, क्योंकि भगवान शिव को प्रसन्न करना बेहद ही आसान है। और जो देवों के देव महादेव को प्रसन्न कर लेता है, उसके जीवन में किसी भी प्रकार के दुख कभी नहीं रहते। आज हम आपको जो मंत्र सुनाने वाले हैं, यदि कोई भी व्यक्ति इस छोटे से मंत्र को कम से कम 21 बार सच्चे मन से जाप कर लेता है, तो उसकी सभी मनोकामना उसी क्षण पूर्ण होने लगती हैं। फिर चाहे आपको धन की कामना हो या फिर आपके जीवन में अपने सबसे प्रिय व्यक्ति से मिलने की तमन्ना हो, या आप अपने बच्चों के भविष्य के लिए चिंतित हैं, आप चाहते हैं कि उनका भविष्य सुरक्षित रहे, अच्छा बने, ऐसी सभी प्रकार की इच्छाएं छोटे से मंत्र से पूर्ण हो सकती हैं। आपको केवल इस मंत्र को 21 बार जाप करना है। किंतु यदि आप समय के अभाव के कारण इस मंत्र को जाप करने में असमर्थ हैं, तो इसे अपने मोबाइल पर लगाकर छोड़ दीजिए और शुरू से लेकर अंत तक चलने दीजिए। जब आप ऐसा करेंगे तो आपको भगवान शिव द्वारा वह सब कुछ प्राप्त होगा जो आप चाहते हैं। तो चलिए बिना किसी देरी के इस अद्भुत और चमत्कारी मंत्र की शुरुआत करते हैं। मंत्र है: हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन मां शृणु पुकाराम, मां धन्वान्
भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु।
हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां
शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां
मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान्
भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु।
हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां
मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां
मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान्
भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु।
शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां
पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां
मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु। हे शिव भगवन् मां शृणु पुकारां, मां धन्वान् भूत्वा वरदानं कुरु।